अथाष्टादशोऽध्यायः। श्रीशुक उवाच। अथ कृष्णपरिवृतो नातिभिर्मुदितात्मभिः अनुगीयमानोऽन्यविशद् व्रजं गोकुलमण्डितं। व्रजे विक्रीडितोरेवं गोपालच्छद्ममायया ग्रीष्मो नामर्तुरभवन्नातिप्रेयाञ्छरेरिणाम्। स च वृन्दावनगुणैर्वसन्त इव लक्षितः यत्रास्ते भगवान् साक्षात् रामेण सह केशवः। यत्र निर्जरनिह्रादनिवृत्तस्वनजिल्लिकम् शश्वत्तच्छीकरर्जीषद्रुममण्डलमण्डितम्। सरित्सरप्रस्रवणोर्विवायुना कह्लारकञ्जोत्पलरेणुहारिणा। न विद्यते यत्र वनौकसाम्दवो निदागवन्यर्कभवोतिशाद्वले। अगाधतोय हृदिने तटोर्मिभिर्द्रवत्पुरिष्याः पुलिनैः समन्ततः। न यत्र चण्डांशुकरा विशोल्बणा भुवोरसं शाद्वलितं च गृह्णते। वनं कुसुमितं श्रीमन्नदच्चित्रमृगद्विजं गायन्मयूरभ्रमरं कूजत्कोकिलसारसं। क्रीडिष्यमाणस्तत्कृष्णो भगवान् बलसंयुतः वेणुं वीरणयन् गोपैर्गोदनिः संवृतो विशद्। प्रवालबर्हस्तबकस्रग्धातु कृतभूषणः रामकृष्णादयो गोपा नृतुर्युर्जगुः। कृष्णस्य नृत्यतः केचिज्जगुः केचिदवादयन् वेणुपाणितलैः प्रशंसूरथापरे। गोपजातिप्रतिच्छन्नौ देवा गोपालरूपिणः ईडिरे कृष्णरामौ च नटा इव नटं नृप। ब्राह्मणैर्लङ्घनिक्षेपैरास्फोटनविकर्षणैः चिक्रीडतुर्नियुद्धेन काकपक्षधरौ क्वचित्। क्वचिन्नृत्यत्सु चान्येषु गायकौ वादकौ स्वयं शशंसतुर्महाराज साधु साध्वितिवादिनौ। क्वचिद्बिल्वैः क्वचित् कुम्भैः क्वचामलकमुष्टिभिः अस्पृश्य नेत्रबन्धाद्यैः क्वचिन्मृगखगेहया। क्वचिच्च दर्दुरप्लावैर्विविधैरुपहासकैः कदाचित् स्पन्दोलिकया कर्हिचिन्नृपचेष्टया। एवं तौ लोकसिद्धाभिः क्रीडाभिश्चेरतुर्वने नद्यद्रिकोणिकुञ्जेषु काननेषु सरस्सु च। पशुश्चारयतो गोपेस्तद्वने रामकृष्णयोः गोपरूपे प्रलम्बो गादसूरस्तज्जिहीर्षया। तं विद्वानपि दाशार्हो भगवान् सर्वदर्शनः अन्वमोदत तत्सख्यं पदं तस्य विचिन्तयन्। तत्रोपाहूय गोपालान् कृष्णप्राह विहारवेत्। हे गोपा विहरिष्यामो द्वन्द्वीभूय यथायथम्। तत्र चक्रुपरिवृढौ गोपा रामजनार्दनौ कृष्णसङ्गट्टिनः केचिदासन् रामस्य चापरे। आचेरोर्विविधा क्रीडा बाह्यवाहकलक्षणाः यत्रारोहन्ति जेतारो वहन्ति च पराजितः। वहन्तो वाह्यमानाश्च
चारयन्तश्च गोदनं भाण्डेरकं नामवटं जग्मुकृष्णपुरोगमः रामसङ्गट्टिनो यर्हि श्रीरामवृषभादयः क्रीडायां जैनस्तांस्तानुः कृष्णादयो नृप वाह कृष्णो भगवान् श्रीरामानं पराजितः वृषभं भद्रसेनस्तु प्रलम्बो रोहिणीसुतम् अविषह्यं मन्यमानः कृष्णं दानवपुङ्गवः वहन् द्रुततरं प्रागादवरोहणतःपरम् तमुद्वहन् धरणिधरेन्द्रगौरवम् महासुरो विगतरयो निजं वपुः स आसितः पुरटपरिच्छदो बभौ तडिद्युमानोडुपतिवाडिवाम्बुदः निरीक्ष्य तद्वपुरलमम्बरे चरत् प्रदीप्तदृग्भ्रुकुटितटोग्रदंश्रकम् गलच्छिखं कटककिरीटकुण्डलत्विषाद्भुतम् अलधर ईषदत्र सत् अथागतस्मृतिरभयोरिपुम्बलो विहाय सार्थमिव हरन्तमात्मनः वृषाहनच्छिरसि दृढेन मुष्टिना सुरादिपो गिरिमिव वज्ररंहसा स आहतः सपदि विषेणमस्तको मुखाद्वमन् रुदिरमपस्मृतोऽसुरः महारवम् व्यसुरपतत्समीरयन् गिरिर्यथा मगवत् आयुधाहतः दृष्ट्वा प्रलम्बं निहतं बलेन बलशालिना गोपाः सविस्मिता आसन् साधु साध्वितिवादिनः आशिषोभे गृणन्तस्तं प्रशंसुस्तदर्हणम् प्रेत्यागतमिवालिङ्ग्य प्रेम विह्वलचेतसः पापे प्रलम्बे निहते देवः परमनिवृतः अभ्यवर्षन् बलं माल्यैः शशंसुः साधु साध्विति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे प्रलम्बवधो नामाष्टादशोऽध्यायः।